तन्तुवो जलदश्यामाः सार्ङ्गज्याघातकर्कशाः त्रैलोक्यमण्डपस्तम्भाः चत्वारो हरिबाहवः। अस्माभिः दृष्टं यत् मुख्यार्थ विशिष्ट लक्ष्यार्थोपस्थापिका लक्षणा उपादान लक्षणा उच्यते। उपादान लक्षणया तादृशः लक्ष्यार्थः उपस्थाप्यते यत्र मुख्यार्थः अपि प्रविष्टः भवति। एषा उपादान लक्षणा अर्थांतर संक्रमित वाच्य ध्वनेः मूलं भवति इति पूर्वं प्रतिपादितम्। एतस्याः लक्षणायाः लक्षणं स्वसिद्धये पराक्षेपः उपादानम् इति दत्तम्। पुनः द्वितीयः भेदः वर्तते लक्षणलक्षणा। एतस्याः लक्षणम् अस्ति परार्थं स्वसमर्पणं लक्षणम्। यया लक्षणया शब्दः स्वकीयम् अर्थं तस्य अर्थस्य अन्वयस्य सिद्धये त्यजति। अतः परार्थं स्वकीयस्य अर्थस्य समर्पणं त्यागः यया वृत्त्या भवति सा वृत्तिः लक्षणलक्षणा उच्यते। अस्य वृत्तिग्रन्थस्य व्याख्यानं विधीयते। कारिकाग्रन्थः एषः अस्ति, तस्य व्याख्यानं वृत्तौ वर्तते। गंगायां घोषः इत्यत्र तटस्य घोषाधिकरणत्व सिद्धये गंगा शब्दः स्वार्थम् अर्पयति इत्येवमादौ लक्षणेन एषा लक्षणा। मध्ये विद्युद्वशात् विघ्नः जातः। इदानीं पुनः प्रारभे परार्थं स्वसमर्पणं लक्षणम् अर्थात लक्षणलक्षणा उच्यते। अस्य कारिका ग्रंथस्य व्याख्यानं विधीयते। गंगायां घोष इत्यत्र घोषाधिकरणत्व सिद्धये गंगा शब्दः स्वार्थम् अर्पयति इति। परार्थम् इति पदं प्रयुक्तम्। अत्र परशब्देन अन्यः अर्थः गृह्यते। यथा गंगायां घोषः इत्यत्र गंगा शब्दः प्रयुक्तः अस्ति। गंगा शब्दः अत्र स्वकीयं प्रवाह रूपम अर्थम त्यजति।
किमर्थं तर्हि उच्यते परः यः शब्दः वर्तते गंगा भिन्नः यः शब्दः अस्ति घोषः इति शब्दः तस्य यः अर्थः वर्तते घोषरूपः अर्थः तस्य अधिकरणत्वं यथा सिद्ध्येत तथा गंगा शब्दः अत्र स्वकीयं प्रवाहरूपम् अर्थं त्यक्त्वा तटरूपम् अर्थं बोधयति उपस्थापयति येन तटरूपे अर्थे परार्थस्य घोषस्य अधिकरणत्वं सिद्ध्येत। अतः अत्र शब्देन स्वार्थस्य त्यागः क्रियते स्वस्वत्यार्थस्य त्यागः क्रियते एवं अन्य पदार्थस्य अन्वयस्य सिद्धये अन्यः अर्थः उपस्थाप्यते। इह मुख्यार्थः केवलम् उपलक्षणं भवति। उपलक्षणं तत् उच्यते अत्र यत् स्वसंबद्धम् अर्थम् उपस्थापयति किंतु स्वयं तत्र न अन्वेति। अत्र प्रवाह रूपः अर्थः यः वर्तते तेन अर्थेन तदर्थद्वारा वा गंगा शब्दः तटरूपम् अर्थम् उपस्थापयति। यत्र तटरूपे अर्थे उपस्थिति विषयः गंगा पदार्थः प्रवाहः न भवति। अतः अत्र उपलक्षणं वर्तते यथा काकवन्तो देवदत्तस्य गृहाः इत्यत्र काकपदं देवदत्त गृहस्य उपलक्षकं भवति किंतु देवदत्त गृह पदेन उपस्थितः यः भवति देवदत्त गृहरूपः पदार्थः तत्र स अन्वितः न भवति। देवदत्त गृहम् इति पदश्रवणेन गृहविशेषस्य या उपस्थितिः भवति तस्याः उपस्थितेः विषयः काकः तत्र न भवति। तो यथा काकः देवदत्त गृहस्य उपलक्षणं भवति तथैव अत्र मुख्यार्थः अन्यार्थस्य उपलक्षकं भवति उपलक्षणं भवति किंतु मुख्यार्थे किंतु लक्ष्यार्थे मुख्यार्थस्य प्रवेशः न भवति। अत्र मुख्यार्थेन केवलः लक्ष्यार्थः उपस्थाप्यते। तत्र लक्ष्यार्थे मुख्यार्थस्य प्रवेशः न भवति। एवं वक्तुं शक्यते यद् यया लक्षणया शब्दः मुख्यार्थेन असंबद्धम् अर्थम् उपस्थापयति सा लक्षणा लक्षणलक्षणा उच्यते। तदेव उक्तम् अत्र
गंगायां घोषः इत्यत्र तटस्य घोषाधिकरणत्वसिद्धये गंगा शब्दः स्वार्थम अर्पयति इति एवमादौ लक्षणेन अर्थात उपलक्षणेन उपलक्षण हेतुत्वात् ऐसा लक्षणा भवति अर्थात लक्षण लक्षणा भवति। इत्थं निष्कर्ष रूपेण वक्तुं शक्यते यया लक्षणया मुख्यार्थ विशिष्टस्य अन्यस्य अर्थस्य उपस्थितिः भवति सा लक्षणा उपादान लक्षणा उच्यते। एवं यया लक्षणया मुख्यार्था विशिष्टस्य केवलस्य अन्यस्य अर्थस्य उपस्थितिः भवति सा लक्षणा लक्षणा उच्यते। तदेव उक्तं स्वसिद्धये पराक्षेपः परार्थं स्वसमर्पणम् उपादानं लक्षणं च इति। अग्रिमा कारिका वर्तते सा द्विधा लक्षणा शुद्धा एव उक्ता भवति शुद्धा एव भवति। उपादान लक्षणा लक्षण लक्षणा च शुद्धा एव भवतः शुद्धात्वम् एव तत्र भवति। तत्र कारणं किं वर्तते तर्हि वृत्तौ लिख्यते उभयरूपा च इयं शुद्धा अस्ति उपचारेण अमिश्रितत्वात्। उपचार शब्देन अत्र सादृश्यं ग्राह्यं सादृश्येन अमिश्रितत्वात् अर्थात उपादान लक्षणा लक्षण लक्षणा च सादृश्य संबंध हेतुका न भवति। अनयोः द्वयोः लक्षणयोः कारणं सादृश्य संबंधः न भवति सादृश्येतरः संबंधः भवति। तो सादृश्येतर संबंधाः यावत्यः लक्षणाः भवन्ति ताः शुद्धाः उच्यन्ते। शुद्धा इति पदेन ताः प्रतिपाद्यन्ते। अत्र कुन्ताः प्रविशन्ति इत्यत्र मुख्यार्थस्य कुन्तस्य लक्ष्यार्थस्य पुरुषस्य च संयोग संबंधः वर्तते। एवं यष्टयः प्रविशन्ति इत्यत्रापि दण्डरूपस्य मुख्यार्थस्य पुरुषरूपस्य लक्ष्यार्थस्य च संबंधः संयोगः एव वर्तते। संयोग संबंधः सादृश्यं नास्ति। एवं गंगायां घोषः इति यद उदाहरणं दत्तं तत्र सामीप्य संबंधः वर्तते। इस सामीप्य संबंधः सादृश्य संबंधः नास्ति। उपचारः सादृश्य संबंधः तत्र भवति यत्र गौणी लक्षणा भवति। यथा गौर्बाहिकः अत्र गोपदार्थः सर्वथा भिन्नः वर्तते। एवं बाहिक पदार्थः शास्त्राचार बहिर्भूतः पुरुष विशेषः देश विशेष वास्तव्यः वा यः पुरुषः स भिन्नः वर्तते।
गोपदार्थात् बाहिक पदार्थयोः अत्यन्तं वर्तते अभेदः। तत्र अभेदः आरोपितः वर्तते। गोपदार्थस्य अभेदः तत्र आरोपितः भवति। अतः गवाभिन्नः बाहिकः इति पूर्वं बोधः भवति, अभेदपूर्वकः तत्र बोधः भवति, किन्तु बाधितत्वात् तस्य बोधस्य पश्चात् गोशब्दस्य गोसदृशे लक्षणा स्वीक्रियते, तदा गोसदृशा भिन्नः बाहिकः इति पश्चात् बोधः भवति। अत्र केनचित् यदा उच्यते गौरबाहिकः तदा पूर्वम् अभेदः प्रतीयते, तदनन्तरं तु भेदः प्रतीयते, अर्थात गवाभिन्नः स बाहिकः न भवितुम् अर्हति। अत्र गोबाहिक पदार्थयोः जाड्यमान्द्यादि धर्म प्रयोज्यं सादृश्यं वर्तते। अतएव उपचारस्य लक्षणं साहित्य दर्पणे कृतम् अस्ति। अत्यंत विषकलितयोः पदार्थयोः सादृश्यातिशय महिम्ना भेद प्रतीति स्थगनम् उपचारः। तो भिन्नयोः पदार्थयोः तत्र भेदस्य प्रतीतिः पूर्वम् आच्छाद्यते, तिरोधीयते। अतः यत्र गौणी लक्षणा भवति तत्र पूर्वम् अभेदः प्रतीयते, आरोपितः अभेदः प्रतीयते, पश्चाच्च लक्षणया तत्र भेदस्य प्रतीतिः भवति। चंद्रसदृशा भिन्नं मुखम् इत्यादौ गौरबाहिकः इत्यादौ च एषैव स्थितिः अस्ति। किन्तु यत्र शुद्धा भवति तत्र पूर्वं भेदः एव प्रतीयते। यथा उच्यते कुन्ताः प्रविशन्ति अथवा कुन्ताः पुरुषाः प्रविशन्ति, तर्हि तत्र कुन्तपदार्थस्य एवं च पुरुषपदार्थस्य पूर्वं भेदः एव प्रतीयते, पश्चात् तु लक्षणामूलया व्यञ्जनया अभेदस्य प्रतीति भवति। यत् कुन्ता भिन्नः अयं पुरुषः वर्तते इति वैयञ्जनिकः बोधः तत्र भवति। तेन कुन्तगत तैक्ष्ण्यादीनां प्रतीतिः पुरुषे भवति। अतएव उपचारेण अमिश्रणात् इति काव्यप्रकाशस्य मूलप्रतीकम् आदाय माणिक्यचन्द्रेण संकेतटीकायाम् उक्तं वर्तते यत् यथा गौरबाहिकः इत्यत्र वस्त्वन्तरे वस्त्वन्तरम् उपचर्यते न तथा तत्रेति भावः। अत्र अभेदप्रतिपत्ति पूर्वमेव अभेदः प्रतीयते।
गौरवाहिकः इत्यत्र पूर्वम् अभेदस्य प्रतिपत्तिः भवति, पश्चात् मध्ये लक्षणया भेदस्य प्रतीतिः भवति, किन्तु अन्ते तु व्यञ्जनया अत्रापि अभेदः एव प्रतीयते। अत्र एवं क्रमः भवति। गौणीलक्षणास्थले गौरवाहिकः इति वाक्यं केनचित् श्रूयते, तर्हि श्रवणानन्तरं श्रोतरि गोः अभेदः वाहिके प्रतीयते। अयम् अभेदबोधः बाधितः भवति। अतः पुनः लक्षणया गोसदृशा भिन्नः वाहिकः इति बोधः भवति, किन्तु तत्र व्यञ्जना आगच्छति लक्षणामूला, अतः व्यञ्जनावशात् पुनः गवाभेदः एव तत्र प्रतीयते। वैयञ्जनिकः बोधः च भवति, स तु बाधितः न स्वीक्रियते। अतएव अत्र माणिक्यचन्द्रेण उक्तं यत् गौरवाहिकः इत्यादौ अभेद प्रतिपत्ति पूर्वम् एव अभेदः प्रतीयते, किन्तु तत्र तु भेद प्रतिपत्ति पूर्वम् कुन्ता प्रविशन्ति इत्यत्र कुन्तपुरुषयोः पूर्वं भेदः प्रतीयते, तदनन्तरं तु तत्र व्यञ्जनया अभेदः प्रतीयते। कुन्ता भिन्नाः पुरुषाः गच्छन्ति इति वैयञ्जनिकः बोधः। लाक्षणिकः बोधस्तु तत्र भवति कुन्तसंयुक्ताः कुन्तधारिणः पुरुषाः गच्छन्ति। अग्रे अस्मिन्नेव मूलग्रन्थे एव प्रतिपाद्यते यत् लक्षणास्थले तत्र लक्ष्यार्थशक्यार्थयोः वैयञ्जनिकः बोधः प्रायेण अभेदरूपः एव भवति इति। इत्थम् अत्र निष्कर्षरूपेण वक्तुं शक्यते यत् शुद्धालक्षणास्थले पूर्वं द्वयोः पदार्थयोः भेदस्य प्रतीतिः भवति, पुनः पारयन्तिकः यः बोधः भवति तत्र अभेदः प्रतीयते, किन्तु यत्र उपचारः भवति, यत्र सादृश्यं भवति, तत्र श्रोतुः आत्मनि पूर्वं गौरवाहिकः इति वाक्यश्रवणात् अभेदप्रतिपत्तिः भवति। तस्यां प्रतिपत्तौ बाधितायां पुनः गोसदृशा भिन्नः वाहिकः इति बोधः भवति। तत्र गोसदृशेन पदार्थेन अभेदः प्रतीयते। पर्यन्ते च गोः वाहिकेन सह अभेदः प्रतीयते, येन गोगतजाड्यमान्द्यादिगुणानां तस्मिन् वाहिके प्रतीतिः भवति। वाहिकनिष्ठत्वेन जाड्यमान्द्यादिगुणानां प्रतीतिः भवति। अतः एषा उपादानलक्षणा यत्र भवति, लक्षणलक्षणा च यत्र भवति, तत्र पूर्वं भेदस्य प्रतीतिः भवति, तदनन्तरं पर्यन्ते अभेदस्य प्रतिपत्तिः भवति इति माणिक्यचन्द्र टीकाकारस्य मतं प्रतिभाति। अत्र उभयरूपा चेयं शुद्धा उपचारेण अमिश्रितत्वात् इति। अग्रिमः ग्रन्थः वर्तते अनयोर्लक्ष्यस्य लक्षकस्य च
न भेदरूपं ताटस्थ्यम् इति। एषा पंक्तिः मुकुलभट्टस्य मतं खण्डयितुं मम्मटेन लिखिता। मुकुलभट्टस्य मतं वर्तते यत् शुद्धा लक्षणा यत्र भवति तत्र पर्यन्ततः अभेदः एव प्रतीयते, भेदः एव प्रतीयते। यथा गंगायां घोषः इत्यत्र तन्मते शक्यार्थः यः वर्तते प्रवाहः, लक्ष्यार्थः यः वर्तते तटः, अनयोः मध्ये भेदस्य प्रतीतिः भवति, यतो हि लक्षणया बोध्यते प्रवाह संबंधी तटः इति। अतः लक्ष्यस्य तटस्य लक्षकस्य अर्थस्य मने प्रवाह रूपस्य अर्थस्य च भेद रूपं ताटस्थ्यं वर्तते, अर्थात भेदः अस्ति। मुकुलभट्टेन उक्तं तटस्थे लक्षणा शुद्धा स्यादारोपस्त्वदूरगे इति तस्य कारिका वर्तते। तो तटस्थे अर्थे मने भिन्ने अर्थे शुद्धा लक्षणा भवति। यत्र शुद्धा लक्षणा भवति तत्र शक्यार्थ संबंधिनी सा लक्षणा भवति। अतः संबंधस्य तत्र प्रत्ययात् भेद संबंधस्य ज्ञानात् उभयोः भेदः प्रतीयते। अतः गंगायां घोषः इत्यत्र शक्य संबंधी प्रवाह संबंधी तटे घोषः इत्येव बोधः जायते। एवं लक्ष्यार्थस्य लक्षकस्य शक्यरूपस्य अर्थस्य च भेदः भवति इति मुकुलभट्टेन अभिधावृत्तमातृकायाम् उक्तम्। तदेव अत्र पूर्वपक्षरूपेण उपस्थाप्यते। अनयोः लक्ष्यस्य लक्षकस्य च न भेदरूपं ताटस्थ्यम्। भेदरूपं मने ताटस्थ्यम् अत्र नास्ति, अर्थात लक्ष्य लक्षकयोः मध्ये भेदस्य प्रतीतिः न भवति। तर्हि कथं भेदस्य प्रतीतिः न भवति? तर्हि अग्रे उच्यते यत् यदि प्रवाह संबंधः एव केवलः तटे बोधयितुम् अभीष्टः स्यात् तदा तु गंगा तटे घोषः इत्येव वदेत्। मुख्य शब्द व्यापारेणैव तत्र तटस्य प्रतिपादनं भवेत्, किन्तु वक्त्रा यत्र किं कृतं तटस्य प्रतिपादनम् अमुख्येन व्यापारेण अर्थात लक्षणया कृतं वर्तते। तत्र लक्षणायाः प्रयोजनं यदि अन्विष्यते तर्हि इदमेव भवति यत् वक्ता तटे शक्यगतान् धर्मान् बोधयितुम् इच्छति, गंगात्वं तत्र प्रतिपादयितुम् इच्छति। अतः लक्षणास्थले लक्ष्यस्य शक्यरूपस्य अर्थस्य न लक्ष्यस्य अर्थस्य एवं लक्षकस्य शक्यरूपस्य अर्थस्य च भेदः प्रतीयते इति वक्तुं न शक्यते। भेद प्रत्यये सति प्रतिपिपादयिषितः प्रतिपादयितुम् इष्टः यः वर्तते
प्रयोजनरूपः अर्थः शैत्यपावनत्वादिरूपः अर्थः तस्य प्रतिपत्तिः न स्यात्। तदेव अग्रे उच्यते तटादीनां गंगादि शब्दैः प्रतिपादने सति तत्वप्रतिपत्तौ तत्वस्य अर्थात गंगात्वस्य तटगतत्वेन प्रतीतौ सत्यां प्रतिपिपादयिषित प्रयोजन संप्रत्ययः भवति। प्रतिपिपादयिषितानि प्रतिपादयितुम् अभीष्टानि यानि प्रयोजनानि सन्ति शैत्यपावनत्वादीनि तेषां संप्रत्ययः भवति, ज्ञानं भवति। तो तटे शैत्यपावनत्वादि प्रतिपत्तेः कारणं वर्तते अमुख्य शब्देन लाक्षणिक शब्देन तटस्य प्रतिपादनम् इति। अग्रे पुनः उच्यते गंगा संबंध मात्र प्रतीतौ तु गंगा तटे घोषः इति मुख्य शब्दाभिधानात् इति मुख्यं यत् वर्तते शब्दस्य तट शब्दस्य अभिधानम् अर्थात अभिधा व्यापारः तस्मात् लक्षणायाः लक्षणा व्यापारस्य कः भेदः स्यात्। यदि तटे प्रवाह संबंधः एव प्रतिपादयितुं बोधयितुं वक्तुः विवक्षितः स्यात् इष्टः स्यात् तदा तु गंगातटे घोषः इति तटशब्देनैव तटस्य बोधं स जनयेत्। किन्तु वक्ता यत्र गंगापदेन तटस्य बोधं जनयति गंगापदे यः अमुख्यः व्यापारः वर्तते लक्षणारूपः व्यापारः आरोपितः तेन स वक्ता तटं प्रत्याययति तटं तत्र बोधयति। अतः लक्षणास्थले शक्यतावच्छेदकस्य गंगात्वस्य गंगात्वादेः प्रतीतिः लक्ष्यार्थे भवति इति मम्मटेन यत्र प्रतिपादितम्। अतः शक्यलक्ष्ययोः भेदः प्रतीयते इति मुकुलभट्टेन यत् प्रतिपादितं तत्संगतं नास्ति। अत्र ग्रंथे मम्मटेन उक्तं यत् तटादीनां गंगादि शब्दैः प्रतिपादने सति तत्वप्रतिपत्तिः भवति। अर्थात तटादिषु तत्वस्य शक्यतावच्छेदकस्य गंगात्वादेः प्रतीतिः भवति इति मम्मटेन उक्तम्। तर्हि यत्र पुनः प्रश्नः भवति यत् गंगापदेन लक्षणया तटं यत् उपस्थाप्यते तत्र तटत्वेन तटस्य उपस्थितिः भवति अथवा शक्यतावच्छेदकं यद् गंगात्वं वर्तते तद्रूपेण तटस्य उपस्थितिः भवति इति प्रश्नः भवति। तर्हि केचन कथयन्ति यत् लक्ष्यतावच्छेदक तटत्वेनैव भवति। तटत्वेन तटः तत्र लक्षणया प्रतीयते लक्षणया बोध्यते तटत्वेन तटः बोध्यते। तो उपस्थितौ तत्र प्रकारः भवति तटत्वम् अर्थात लक्ष्यतावच्छेदकं भवति प्रकारः।
किंतु लक्षणास्थले शाब्दबोधः यदा भवति तर्हि शाब्दबोधः शक्यतावच्छेदक प्रकारकः भवति इति नियमं केचन स्वीकुर्वन्ति। लाक्षणिक बोधस्थले उपस्थितौ प्रकारः अन्यः भवति एवं च शाब्दबोधे प्रकारः शक्यतावच्छेदकम् एव भवति। अतः अत्र शाब्दबोधः जायते गंगात्वविशिष्टे तटे बोधः इति। उपस्थितौ यः प्रकारः भवति स एव शाब्दबोधेऽपि प्रकारः भवति इति समान प्रकारकत्वरूपः यः नियमः वर्तते स नियमः लक्षणास्थले एतैः न स्वीक्रियते। तो लाक्षणिक बोधातिरिक्ते स्थले एव शक्तिग्रहोपस्थिति शाब्दबोधानां समान प्रकारकत्वं स्वीक्रियते। अतः अत्र लक्षणप्रयोज्यः एव शाब्दबोधः तत्र अस्ति। तो तत्त्वस्य प्रतीतिः शक्यतावच्छेदकस्य प्रतीतिः अत्र तु गंगात्वस्य प्रतीतिः तत्र लक्षणप्रयोज्यः अस्ति इति केषाञ्चन मतं वर्तते। किन्तु एतत् मतं समीचीनं नास्ति। रूयकादिभिः विवरणकारादिभिश्च खण्डितं वर्तते यत् लक्षणया शक्यतावच्छेदक रूपेण लक्ष्यस्य न उपस्थितिः कर्तुं जनयितुं शक्यते, नापि च बोधः अपि तत्र जनयितुं शक्यते। यतो हि लक्षणा कल्पनस्य उद्देश्यं वर्तते तादृशः अर्थः तेन तया उपस्थापितः स्यात् यत्र प्रत्यक्ष प्रमाणादि विरोधः न स्यात्, मुख्यार्थबाधः न स्यात्। अतः मुख्यार्थबाधः यदि तत्रापि अवशिष्टः भवति तर्हि भक्षितेऽपि लशुने न शान्तो व्याधिः इति नियमेन लक्षणा स्वीकारः एव तत्र व्यर्थः भवेत्। अतः लक्षणया तादृशस्य अर्थस्य उपस्थितिः स्वीकार्या यत्र बाधः न भवेत्, प्रमाणान्तर विरोधः न भवेत्। अतः लक्षणया न शक्यतावच्छेदक रूपेण नापि च शक्यतावच्छेदक रूपेण न उपस्थितिः क्रियते नापि बोधः जन्यते। अतः लक्षणया पूर्वं तटत्वेन तटस्य उपस्थितिः स्वीकार्या। अतः पूर्वं लक्षणया बोधः जातः तटे घोषः अस्ति इति लाक्षणिकः शाब्दबोधः घोषाधिकरणत्वं तटे इति। पश्चात् तु अत्र व्यञ्जना आगच्छति। अत्र गंगा शब्दस्य प्रयोगः यः कृतः वर्तते स तटबोधनाय कृतः वर्तते। यद्यपि गंगा शब्दः प्रवाह विशेषस्य बोधकः अस्ति, तो एकः नियमः वर्तते यत् अन्यार्थकस्य शब्दस्य अन्यस्मिन् अर्थे प्रयोगः तदर्थ गत धर्मलाभाय एव भवति। महिमभट्टेन अपि व्यक्ति विवेके उक्तं यत् अतिदेश प्रकारोऽयम् अर्थान्तरे
शब्दाभिनिवेशो नाम। अत्र गंगा शब्देन तटस्य लक्षणया उपस्थितिः कृता। तर्हि लक्षणया उपस्थितिः किमर्थं कारिता वक्त्रा इति प्रयोजनं यदि अनुसन्धीयते तर्हि इदमेव सिद्ध्यति यत् अयं वक्ता गंगा शक्यार्थगत धर्मान् तटे बोधयितुम् इच्छति। अतः अत्र व्यंजना समुल्लसति, या व्यंजना लक्षणामूला व्यंजना मन्यते। तो अभिधा मूलया लक्षणा मूलया व्यंजनया अत्र गंगात्वेन बोधः भवति तटस्य। अब ततश्च शैत्यपावनत्व धर्मादीनामपि प्रतीति भवति। एवं गंगात्व विशिष्टे तटे घोषः शैत्यपावनत्वादि धर्म विशिष्टे तटे घोषः एतादृशः यः बोधः वर्तते स व्यंजनया अस्ति, वैयंजनिकः एष बोधः वर्तते, किन्तु तत्र कारणं वर्तते मूलभूता लक्षणा। अत्र गंगापदजन्य तटबुद्धिः या वर्तते, तटोपस्थितिः या वर्तते, सा एव वाच्य धर्मान् तत्र ग्राहयति। अतएव विवरण टीकायां प्रतिपादितम् अस्ति यत् गंगापदजन्य तटबुद्धिः अवाचक शब्द प्रयोगत्वावच्छेदेन लक्ष्ये वाच्य धर्म ग्राहकत्व व्युत्पत्तेः। अर्थात यत्र लक्षणया पदार्थस्योपस्थापनं तत्र शक्य धर्मबोधः भवति इति कार्यकारणभावः स्वीकृतः वर्तते। अतः मूले यदुक्तं यत् तटादीनां गंगादि शब्दैः प्रतिपादने तत्वप्रतिपत्तौ प्रतिपिपादयिषित प्रयोजन संप्रत्ययः इति, तत्र तत्वप्रतिपत्तिः मम्मटस्यापि अलङ्कारशास्त्रस्यापि व्यञ्जनया एव सम्मता वर्तते। मुकुलभट्टः यः अस्ति स तु अभिधावादी आचार्यः, स अभिधायाः भेदद्वयं करोति। मुख्याभिधा अमुख्याभिधा अमुख्याभिधायाः षट्भेदाः ये लक्षणा शब्देनापि मुकुलभट्टेन निगद्यन्ते। तन्मते व्यङ्ग्यार्थोऽपि लक्ष्यार्थ एव अस्ति इति तु तत्र अन्या व्यवस्था वर्तते। किन्तु अत्र मम्मटः तटस्थे लक्षणा शुद्धा इति कारिकांशः यः वर्तते मुकुलभट्टस्य, तमेव कारिकांशम् अत्र आलोचयति। अनयोर्लक्ष्यस्य लक्षकस्य च न भेदरूपं ताटस्थ्यम् इति कथनेन तथा अयं करोति। एवं उपादान लक्षणा लक्षण लक्षणा इति लक्षणायाः भेदद्वयं, तत्रापि च उपादान लक्षणा लक्षण लक्षणयोः शुद्धात्वं प्रतिपादितम्। एवं च मुकुलभट्टस्य यत् मतं वर्तते तदपि आलोचितं। मध्ये गौरनुबन्ध्यः इत्यत्रापि मुकुलभट्टस्य यत् मतं तदपि समालोचितं। तत्र हि प्रतिपादितं
यत् व्यक्तेः बोधः अनुमानेन अर्थात अर्थापत्या एव भवति, अतः तत्र लक्षणा न प्रवर्तते। एवं च तीनो देवदत्तो दिवा न भुङ्क्ते इत्यादौ अपि उपादानलक्षणायाः अवसरः नास्ति, अतः तत्रापि श्रुतार्थापत्तेः एवं च अर्थापत्तेः वा प्रसंगः तत्र भवति। इत्थं समासेन वक्तुं शक्यते यत् यया लक्षणया मुख्यार्थ विशिष्टः अन्यः अर्थः उपस्थाप्यते सा वर्तते उपादानलक्षणा। यया लक्षणया मुख्यार्था विशिष्टः मुख्यार्थेन असंबद्धः अर्थः उपस्थाप्यते, अर्थात यया लक्षणया तादृशस्य अर्थस्य उपस्थितिः भवति यस्याम् उपस्थितौ मुख्यार्थः विषयः न भवति, सा लक्षणा लक्षणलक्षणा। एवं यया लक्षणया तादृशः अर्थः उपस्थाप्यते यस्य अर्थस्य उपस्थितौ मुख्यार्थोऽपि विषयत्वेन प्रविष्टः भवति,